नमस्ते स्नेहितरे वाराहि अष्टोत्तरशतनामावळि ॐ वराहवदनायै नमः ॐ वाराहै नमः ॐ वररूपिण्यै नमः ॐ क्रूडाननायै नमः ॐ कोलमुख्यै नमः ॐ जगदाम्बै नमः ॐ तारुण्यै नमः ॐ विश्वेश्वर्यै नमः ॐ शज्ञायै नमः ॐ चक्रिण्यै नमः ॐ कड्गशूलगदाहस् थै नमः ॐ मुसलधारिण्यै नमः ॐ अलसाखादिसमायुक्तायै नमः ॐ अलसाखादिसमायुक्तायै नमः ॐ भक्तानां हभयप्रदायै नमः ॐ भक्तानां हवयप्रदायै नमः ॐ हिष्टार्तदायिन्यै नमः ॐ गोरायै नमः ॐ महागोराह नमः ॐ महामायायै नमः ॐ वार्तालय नमः ॐ जगदीश्वर्यै नमः ॐ अन्दे अन्दिन्यै नमः ॐ रुन्दे रुन्दिन्यै नमः ॐ जम्बे जम्बिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ॐ देवेश्यै नमः ॐ शत् तृनाशिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्यस्थायै नमः ॐ उन्मताभैरवाग्नस्थायै नमः ॐ कपिललोचनायै नमः ॐ पश्चिमै नमः ॐ लोकेश्वै नमः नीलमणिप्रभायै नमः ॐ अज्ञानाद्रिप्रतिकाशायै नमः ॐ सिंहरुडायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः नीलायै नमः ॐ इन्दिवरसन्निभायै नमः ॐ गणस्थनसमोपेथाय नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोभद्रवनशिन्यै नमः ॐ सगुणायै नमः ॐ निष्कलाय नमः विद्यायै नमः ॐ नित्यायै नमः ॐ विश्ववस्कर्यै नमः ॐ महारूपायै नमः ॐ महेश्वर्यै नमः ॐ माहेन्द्रथायै नमः ॐ विश्ववापिन्यै नमः ॐ देव्यै नमः ॐ देव्यै नमः ॐ पशूनां अभयत्कर्यै नमः ॐ पशूनाम् अभयत् र्यै नमः ॐ कालिकायै नमः ओ भयदाय नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाग्नाय नमः ॐ परश्वरवल्लभाय नमः ॐ धायै नमः ॐ सुधाय नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः ॐ वराह देह तायै नमः ॐ श्रोणीवारालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्यायै नमः ॐ शुभदायै नमः ॐ शुभदायै नमः ॐ अशुभवारिण्यै नमः ॐ शत्रूणां वाक्स्तम्भनाकारिण्यै नमः ॐ श तॄणां गतिस्तम्भनाकारिण्यै नमः ॐ शत्रूणां गतिस्ताम्भनकारिण्यै नमः ॐ शत्रॄणां मतिस्तम्भनाकारिण्यै नमः ॐ शत्रॄणां अक्षिस्थम्भनकारिण्यै नमः ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः ॐ शत्रूणामुकस्तम्भिन्यै नमः ॐ श ॄणां धिम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्ठनुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयघ् ै नमः ॐ सर्वशत्रुसाधनारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणाकारिण्यै नमः ॐ भैरवी प्रियायै नमः ॐ मन्त्रात्मिकाय नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्यै नमः ॐ श्रेयस्कर्यै नमः ॐ चिन्तितार्थप्रदायिन्यै नमः ॐ भक्तालक्ष्मीविनाशिन्यै नमः ॐ समप्यै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहुवाराहै नमः ॐ स्वप्नवाराहै नमः ॐ भगवथै नमः ॐ ईश्वर्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वराध्यायै नमः ॐ सर्वमयायै नमः ॐ सर्वलोकात्मिकायै नमः ॐ महिषासनायै नमः ॐ बृहद्वारायै नमः

ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು